ॐ श्रीकृष्णाय परमात्मने नमः श्रीमद्भगवद्गीता अधः प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे मा समवेता युयुत्सवः वामकां पाण्डवाच्चैव कुरु कुर्व किमकुर्वत सञ्जयः सञ्जय उवाच दुष्ट्वात् पाण्डवानेकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पत्ययितां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूडां ध्रुपदपुत्रेण दवशिष्येण धीमता अत्र सुरा महिश्वासा भीमार्जुनसमायुधि युयुधानो विराटच्च ध्रुपदच्च महारधा दुष्टकेतुच्छेखितानः काशीराजच्छ वीर्यवान् पुरजिकुन्तिभोज सैवज्य नरपुङ्गवः मन्युच्च विक्रान्तः उत्तमौजाच्य वीर्यवान् सौभद्रोद्रौपदेयच्च सर्व एव महारदाः अस्माकं तु विशिष्टाय तानि बोधाद्विजोत्तमा नामकान नायकाना नायका मम सैन्यस्य संज्ञार्थं तान् 브వీమితే భవన్ భీష్మచ కర్ణజ కృభజ్జ సమతిం జయః అశ్వద్ధామ వికర్ణజ సోమదత్తిస్ సదైవజ अन्वेष बहवः सूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वदमेतेषां बलं भीमाभिरक्षितम् आयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जय नन् हर्षं गुरुवृद्धपितामहः सिंहनादं विनोदच्चैः शङ्कं दद्मो प्रतापवान् ततः शङ्काच भेर्यच पणवाकगोमुखाः सशब्दस्तु मुलो भवतु ततस्वेतैर्यहैर्युक्ते महती सन्ध्यने स्थितौ य माधवपाण्डवच्चैव दिव्यौ शङ्कौ ददो ददोध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः प्रौढं दद्मो महाशङ्खं भीमकर्मावि भीमकर्मा भी वृगोधरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्सह देवज सुगोचमहि मणिपुष्पकसा शिखंडी च महारद दृष्ट्युम विराट सा पराजिता दुपद द्रौपदेयच पृथिवीपते सौभद्रच्च महाबाहूंका पृथक पृथक सघों शोधातराष्ट्राण हृदयान व्यधारयत नभच पृथ्वी चुम तुम व्यनुनादय आदव्यस्तिता, दृष्ट्र दातराष्टान कपिध्वज वृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषि केशं तदा वाक्यं मिदुमावहमहीपते वा अर्जुन उवाच सेनयोरुभयोर्मध्ये रतं यावदेता निरीक्षेहं यद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योच्यमानानवेक्षेहं ययेतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रेचिकिशवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारतात् सेन सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थपच्चयितां समवेतान् कुरु निति तत्रापस्य स्थि स्थितान् पार्थः पितॄन् पितॄ नदपिता महान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथाशुरा श्वशुरान् सुहृदयश्चैव सेनयोरुभयोरपि तान् समेक्षस्य कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्ट विष्टं विष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दुष्ट्वे मम स्वजनं कृष्ण युयुजं समुपसितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति पेपदुच्चरी मे रोम हजाराएंते जायते गाडी वं संस्रते हस्ता त्वक्चैवापरिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि विपरीतानि केशवा न च न च श्रेयोनुपश्यामि हत्वा स्वजनसमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्ये न गोविन्द किं भोगैर्च जीवितेन वा येष मर्दे काङ्क्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तदैव च पितामहः पौत्राः श्यालासम्बन्धित तु मिथ्यामि ज्ञतोऽपि मधुसूदना अपि त्रैलोक्यराज्यस्य हेतो किं नु महीकृते निहत्यधार्तराष्ट्रान्नः का प्रीतास्य जनार्दना पापमेवाश्रयेदस्मान् हत्वैता तायिन तायिनः तस्मान् न धावयं हन्तुं धातराष्टान् स्वबान्धवान् स्वजनं हितकं हत्वा सुखिनस्त्वा सुखिनस्त्वामाधवान् यद्यप्येतेन पश्यन्ति लोभोपव लोभोपहतश्चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितं कुलक्षयकृतं दोषं प्रशस्यद्भृजनार्धना कुलक्षय मे प्रणश्यन्ति कुलधर्मासनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोभिवर्चता अधर्मा भवत्ष्ण प्रदुष्य कुल स्त्रीय श्रीशु दुष्ट श्री श्रीशु दुष्टा सुवाय जायते वर्ण शंकर शंकर नरकाय कुलज्ञा कुल से प पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसंकरकारकैः उच्चादं ते जातिधर्माः

यद्राज्या सुखलोभेना हम तो स्वजनम्जुताम अस्त्र शस्त्र अस् अस्त्र शस्त्र प्रदि मतीकारम आस, अशस्त्र शस्त्रणय धातराष्टे हण्यु ते क्षेम तरम व क्षेमतर भवत्जयुवाच एवं मुक्ताजनसख्य रथोपस्थबुपा उपावशत विसृज विसृज्य सपशसनं चापं शोक शोकसंविघ्नमानसः ॐ तस्सत्ति श्रीमद्भगवद्गीतासु उपनिषत्तु श्री ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः